त्रिदलम् त्रिगुणाकारम् त्रिनेत्रम् च त्रियायुधम् त्रिजन्म पाप संहारम् शिवार्पणम् त्रिशाखैः बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव करिष्यामि एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् तिलपर्वतकोटयः काञ्चनम् शीलदानेन एकबिल्वम् शिवार्पणम् काशीक्षेत्रनिवासम् च कालभैरवदर्शनम् प्रयागे माधवम् दृष्ट्वा एकबिल्वम् शिवार्पणम् इन्दुवारे व्रतम् स्थित्वा निराहारो महेश्वर नक्तम् हौष्यामि देवेश एकबिल्वम् शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिक कृतम् तथा तटाकादि च सन्तानम् एकबिल्वम् शिवार्पणम् अखण्ड आयुतं शिवपूजनम् कृतं नाम सहस्रेन एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वम् शिवार्पणम् कालग्रामेषु विप्राणाम् तटाकम् दशकूपयो यज्ञकोटिसहस्रश्च एकबिल्वं शिवार्पणम् िकोटिसहस्रेषु अश्वमेध महादानं। कोटिकन्यामहादानम् एकबिल्बम् शिवार्पणम् बिल्वानाम् दर्शनम् पुण्यम् स्पर्शनम् पापनाशनम् अघोरपापसंहारम् एकबिल्बम् शिवार्पणम् सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते అనేక వ్రత కోటీ